अथैकोनविंशः सर्गः। तच्छ्रुत्वा राजसिंहस्य वाक्यमद्भुतविस्तरम् हृष्टरोमा महातेजा विश्वामित्रोऽभ्यभाषत। सदृशम् राजशार्दूल तवैवम् भुवि नान्यतः। महावंशप्रसूतस्य वसिष्ठव्यपदेशिनः यत्तु मे हृद्गतम् वाक्यम् तस्य कार्यस्य निश्चयम्। कुरुष्व राजशार्दूल भव सत्यप्रतिश्रवः। अहम् नियममातिष्ठे सिद्ध्यर्थम् पुरुषर्षभ। तस्य विघ्नकरौ द्वौ तु राक्षसौ कामरूपिणौ वव्रेतु बहुशश्चीर्णे समाप्त्याम् राक्षसाविमौ। मारीचश्च सुबाहुश्च वीर्यवन्तौ सुशिक्षितौ तौ माम् सरुधिरौखेण वेदिम् तामभ्यवर्षताम्। अवधूते तथा भूते तस्मिन्नियमनिश्चये कृतश्रमो निरुत्साहस्तस्माद्देशादपाक्रमे। न च मे क्रोधमुत्सृष्टुम् बुद्धिर्भवति पार्थिव। तथा भूता हि साचर्या न शापस्तत्र मुच्यते। स्वपुत्रम् राजशार्दूल रामम् सत्यपराक्रमम् काकपक्षधरम् वीरम् ज्येष्ठम् मे दातुमर्हसि। शक्तो ह्येष मया गुप्तो दिव्येन स्वेन तेजसा। राक्षसा ये विकर्तारस्तेषामपि विनाशने। श्रेयश्चास्मै प्रदास्यामि बहुरूपम् न संशयः। त्रयाणामपि लोकानाम् येन ख्यातिम् गमिष्यति। न च तौ राममासाद्य शक्तौ स्थातुम् कथञ्चन। न च तौ राघवादन्यो हन्तुमुत्सहते पुमान्। वीर्योत्सिक्तौ हितौ पापौ कालपाशवशम् गतौ। रामस्य राजशार्दूल न पर्याप्तौ महात्मनः। न च पुत्रगतम् स्नेहम् कर्तुमर्हसि पार्थिव। अहम् ते प्रतिजानामि हतौ तौ विद्धि राक्षसौ। अहम् वेद्मि महात्मानम् रामम् सत्यपराक्रमम्। वसिष्ठोऽपि महातेजा ये च मे तपसि स्थिताः। यदि ते धर्मलाभम् तु यशश्च परमम् भुवि स्थिरमिच्छसि राजेन्द्र रामम् मे दातुमर्हसि। यद्यभ्यनुज्ञाम् काकुत्स्थ ददते तव मन्त्रिणः। वसिष्ठप्रमुखाः सर्वे ततो रामम् विसर्जय। अभिप्रेतमसंसक्तमात्मजम् दातुमर्हसि। दशरात्रम् हि यज्ञस्य रामम् राजीवलोचनम्। नात्येति कालो यज्ञस्य यथायम् मम राघव। तथा कुरुष्व भद्रन्ते मा च शोके मनः कृथाः। इत्येवमुक्त्वा धर्मात्मा धर्मार्थसहितम् वचः विरराम महातेजा विश्वामित्रो महामतिः। स तन्निशम्य राजेन्द्रो विश्वामित्रवचः शुभम्। शोकेन महताविष्टश्चचाल च मुमोह च। लब्धसंज्ञस्तदोत्थाय व्यशीदत भयान्वितः। इति हृदयमनोविदारणम् मुनिवचनम् तदतीव शुश्रुवान्। नरपतिरभवन्महान् महात्मा व्यथितमनाः प्रचचाल चासनात्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 19 सर्गः।